हरि ओम श्री गुरुभ्यो नमः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। वेलकम टू सेशन 29 ऑफ विष्णु सहस्रनामम लर्निंग। इन दिस लेसन फर्स्ट वी विल रिव्यू व्हाट वी हैव लर्नड इन द प्रीवियस सेशन, सो प्लीज सिंग अलोंग विद मी। उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरहारक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रीः जितमन्युर्भयापहः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः। अनादिर्भूर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः जननो जनजन्मादिः भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासः प्रजागरः ऊर्ध्वगः सत्पदाचारः प्राणदः प्रणवः पणः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्ममृत्युजरातिगः। एक्सलेंट वर्क। Now let's get started with session 29. In this session, first I will say one to two words. Please repeat after me. Bhurbhuvah Swastarustarah Savita Prapitamahah यज्ञो यज्ञपतिर्यज्वा यज्ञांगो यज्ञवाहनः यज्ञभृद् यज्ञकृद् यज्ञी यज्ञभोग्यज्ञ साधनः यज्ञान्तकृद् यज्ञगुह्य मन्नमन्नादयेव च आत्मयोनिः स्वयं जातो वैखानः सामगायनः देवकी नन्दनः श्रष्ठा क्षितीशः पापनाशनः
शंख भृन्नंदकी चक्री शांगधन्वा गदाधरः रथांगपाणि रक्षोभ्यः सर्व प्रहरणायुधः। सर्व प्रहरणायुध ओम नमः इति वनमाली गदी शांगी शंखी चक्री च नंदकी श्रीमान् नारायणो विष्णुः वासुदेवो भि रक्षतु। Excellent work. Now let's do that one more time. First I will say 1 to 2 words. Please repeat after me. Bhurbhuvah Swastarustarah Savita Prapitamahah यज्ञो यज्ञपतिर्यज्वा यज्ञांगो यज्ञवाहनः यज्ञभृद् यज्ञकृद् यज्ञी यज्ञभोग्यज्ञ साधनः यज्ञान्तकृद् यज्ञगुह्य मन्नमन्नादयेव च आत्मयोनिः स्वयं जातो वैखानः सामगायनः देवकी नंदनः श्रष्ठा क्षितीशः पापनाशनः शंखभृन्नंदकी चक्री शांगधन्वा गदाधरः रथांगपाणि रक्षोभ्यः सर्व प्रहरणायुधः। सर्व
प्रहरणायुध ओम नमः इति वनमाली गदी शांगी शंखी चक्री च नंदकी श्रीमान् नारायणो विष्णुः वासुदेवो भि रक्षतु। Great job. Now let's try to do one sentence at a time. First I will say, please repeat after me. भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञांगो यज्ञवाहनः यज्ञभृद् यज्ञकृद् यज्ञी यज्ञभुग् यज्ञसाधनः यज्ञान्तकृद् यज्ञगुह्यमन्नमन्नादयेव च आत्मयोनिः स्वयं जातो वैखानः सामगायनः देवकीनन्दनः स्रष्टा क्षितीशः पापनाशनः शङ्खभृन्नन्दकी चक्री शाङ्गधन्वागदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुध ॐ नमः इति वनमाली गदी शांगी शंखी चक्री च नंदकी
श्रीमान् नारायणो विष्णुः वासुदेवो भीरक्षतु। Excellent work. Now let's do the verses together. Please recite along with me. Bhurbhuvah swastarustarah savita prapitamahah yajno yajnapatir yajva yajnyango yajnyavahanah यज्ञभृद् यज्ञकृद् यज्ञी यज्ञभुग् यज्ञसाधनः यज्ञान्तकृद् यज्ञगुह्यमन्नमन्नाद एव च आत्मयोनिः स्वयं जातो वैखानः सामगायनः देवकीनन्दनः स्रष्ठा क्षितीशः पापनाशनः शङ्खभृन्नन्दकीचक्री शार्ङ्गधन्वागदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुध ॐ नम इति वनमालीगदीशार्ङ्गी शङ्खीचक्री च नन्दकी श्रीमान्नारायणो विष्णुः वासुदेवोऽभिरक्षतु। Excellent work. With this, we will conclude session 29 of Vishnu Sahasranamam learning. Let's meet again in session 30. Sarvam Shri Krishnarpanamastu. Shri Gurubhyo Namaha.